श्रीमद्भगवद्गीतायाः पाठारम्भ। ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। शुक्लाम्बरं धरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्सं पराशरात्मजं वन्दे सुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मविदये वसिष्ठाय नमो नमः। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अबाललोचनः शम्भो भगवान् बादरायणः। अथ षोडशोऽध्याय दैवासुरसम्पद्विभाग योगः। श्री भगवान् उवाच अभयं सत्त्वसंशुद्धि ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपोर्जवम् अहिंसा सत्यमक्रोध त्यागः शान्तिरपैशुनं दया भूतेष्वलोलुप्तं मार्दवं धीरचापलं तेजः क्षमा धृतिः शौच मद्रोहो नातिमानिता भवन्ति सम्पदं दैवीमभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्। दैवी सम्पद् विमोक्षाय निबन्ध्याय सुरीमता मासु च सम्पदं दैवीमभिजातोऽसि पाण्डव। द्वौ भूत सर्गो लोकेऽस्मिन् दैव आसुर एव च दैव विस्तरसः प्रोक्तः आसुरं पार्थ मे शृणु। प्रकृतिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते। असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम्। एतां दुष्टिमवष्टभ्य नष्टात्मानल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। काममाश्रित्य दुष्टुरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। चिन्तामपरिमेयां च प्रलयान्तमुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिन्ताः।
आसपास सतैर्बद्धा काम क्रोध परायणा यन्ते काम भोगार्थ मन्यायनार्थ संचयान् इदमद्य मया लब्धा मिमं प्राप्यसे मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मय्या हतः शत्रु अनिशे चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजमनामस्मि कोऽन्योऽस्ति सदृशो मया जक्षे दास्यामि मोदिष्ये इत्यज्ञानविमोहिता अनेकचित्त विभ्रान्ता मोहजालसमावृतः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तबधा धनमानमदान्विताः जजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः ममात्मपरदेहेषु प्रदिश्यन्तोऽभ्यसूयकाः तानहं दिशतः क्रूरान् संसारेषु नराधमान् क्षिप्राम्यजस्रमसुवा नासुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मम प्राप्यो वकुन्तेय ततो जन्त्यधमं गतिं त्रिविधं नरकस्वेदं द्वारं नशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्रयं त्यजेत् एते विमुक्तः कौन्तेय तमो द्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो जाति परं गतिम् यः शास्त्र विधिमसृज्य वर्तते कामचारतः न स सिद्धिमवाप्नोति न सुखं न परं गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति श्रीमहाभारते सप्तसहस्रं संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद विभाग योग नाम षोडशोऽध्याय भीमस्यापि रणे भंगो मुनेरपि मतिभ्रमा यदि शुद्धमशुद्धं वा मम दोष न विद्यते नमो ब्रह्मणदेवाय गो ब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः मुखं करोति वाचालं पङ्गुलङ्घयते गिरिं
यत्कृपतमं वन्दे परमानन्दमाधव। हरि ओं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। श्री कृष्णार्पणमस्तु, श्री कृष्णार्पणमस्तु, श्री कृष्णार्पणमस्तु। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्।